श्री निर्गुण पादुका दर्शन शांत हो श्री गुरु दत्ता मम चित्ता शमवी शांत हो

सर्वथा पोहितकर्ता तु स्वजनं भ्राता सर्वथा रुषित्राता भयकर्ता तु भयहर्ता दण्डधरिता तु परिपाता तुजु बात मिना दुधी वार्ता तू आता आश्रयदाता शांत हो गुरुनाथा जरी दंड धरसी यथार्था दर्या मी गाऊनी गाथा तव चरणी नमवू माता तू तथापि दंडिसी देवा कोणाचा मग करू धावा सोडविता तू सदा

कोऽपि दण्डिताहि पापी पुनरपि सुखत तथापि आवरि न च सन्तापि गच्छता स्खलनं क्वापि अस्य मानुनि न च हो कोऽपि निजकृपाले शावोऽपि तु भगवन्तास्ता सता त्राता अडमादी पाऊल पडत सांभाळून मार्गावरता आणता निज विरुदा आणून चित्ता तू त पावन दता वळे आता आम्हावरता करुणाघन तू गुरुनाथा परिवार दासमी हे नवपदी अरपु असार परि अरपुसार संसारा तिहषि करुणा सिंह करुणा करुणासिंधो सु दीनानाथ सुबन्धो आम्हा अगलेशन बाधो वासुदेव प्रार्थित श्रीपादश्रीवल्लभ त्वम् सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारिन्सुकीर्ते घोराकष्टाद्दुद्धरास्मान्नमस्ते नमस्ते त्वन्नो माता त्वम् पिताप्तोऽधिपस्त्वम् त्राता सद्गुरुस्त्वम् त्वाम् सर्वस्व प्रभो विश्वमूर्ते घोरा कष्टात् उद्धरास्मान् नमस्ते पापम् तापम् व्याधिमाधिम् च दैन्यम् भीतिम् क्लेशम् त्वम् ्रातारन्नो वीषयीशास्तजूर्ते घोराकष्टा दुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वम् शरण्योऽकहर्ता कुर्वा त्रेयानुग्रहम् पूर्णराते घोरात् कष्टाद्भरास्मान्नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभक्तिम् सत्सङ्गाप्तिम् देहि भुक्तिम् च मुक्तिम् भावासक्तिम् चाखिलानन्दमूर्ते घोरात् श्लोकपञ्चकमेतद्यो पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेन्नियतो भक्त्या सश्रीदत्तप्रियो श्रीधत्तप्रियो भवे